ॐ श्री गुरुभ्यो नमः हरिः ॐ ॐ ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीता मा गृधः कस्य स्विद्धनम् कुर्वन्नेवेह कर्माणि जिजीविषेचतगं समाः एवं त्वयि नान्यते तोऽस्ति न कर्म लिप्यते नरे असूर्या नामते लोका अन्धेन तमसावृताः तागस्ते प्रेत्याभिगच्छन्ति ये केचा आत्महनो जनाः अने जदेकं मनसो जवीयो नैनब्धेव आप्नुवन् पूर्वमर्षत् तद्धावतो ज्ञानत्येति तिष्ठत् तस्मिन्नपो मा आतरिष्वा आदधाति तदेजति तन्नेजति तद्धूरे तद्भुंतिके तदन्तरस्य सर्वस्य तदु सर्वस्यास्य बाह्यतः यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति सर्वभूतेषु चात्मानं ततो न विजुगुप्सते यस्मिन् सर्वाणि भूतान्यात्मैवाभूद्विजानतः तत्र को मोहकश्योक एकत्वमनुपश्यतः सपर्यगाच्छुक्रमकायौ मौरणमस्नाविरगशुद्धमपापविद्धं कविर्मनीषी परिभू स्वयं भूर्या आतातत्यतोर्तान् व्यदधच्चाश्वतिभ्यः समाभ्यः अन्धं तमः प्रविशन्ति ये विद्यामुपासते ततो भूय इव ते तमोयव विद्याया आगरताः अन्यदेवाहुर्विद्यायान्यदा आहुरविद्यया इति शुश्रुमधीराणां ये नस्तद्विचक्षिरे विद्यां च विद्यां च यस्तद्वेदो भयगः सः अविद्यया मृत्युं तीर्त्वा विद्ययामृतमश्नुते अन्धं तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमोयव सम्भूत्यागरताः अन्यदेवाहुसंभवादन्यदा आहुरसंभवात् इति शुश्रुमधीराणां ये नस्तद्विचक्षिरे सम्भूतिं च विनाशं च यस्तद्वेदो भयगः सः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखम् तत्त्वं पूषन्नपावृणु सत्यधर्माय दृष्टये पूषन्ने कर्षे यमसूर्यः प्राजा आपत्यव्यूहरश्मीन् समूहतेजो यत्ते रूपं कल्याणतमं तत्ते पश्यामि योऽसावसौ पुरुषः सोऽहमस्मि वायुरनिलमं मृतमथेधं भस्मान्तग् शरीरम् ॐ क्रतोस्मर कृतगस्मर क्रतोस्मर कृतगस्मर अग्ने नय सुपता आराये अस्मान् विश्वा आनि देवा वयुना आनि विद्वान् युयोद्यस्मज्जुहुराणमेनो भूयिष्ठां ते नम मुक्तिं विधेम ॐ पूर्णमदः पूर्णमिदं
पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु।